ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ, ಇವತ್ತು ಹೊಸ ಸಂವತ್ಸರವು ಶುರುವಾಗುತ್ತದೆ. ಈ ದಿನವನ್ನು ಯುಗಾದಿ ಎಂದು ಕರೆಯಲಾಗುತ್ತದೆ. ಗುಡಿಪರ್ವ ಅನ್ನುವುದು ಈ ಹಬ್ಬದ ಇನ್ನೊಂದು ಹೆಸರು. ಈ ಸಂವತ್ಸರದ ಹೆಸರು ಪರಾಭವ ಸಂವತ್ಸರ. ಹೊಸ ಸಂವತ್ಸರದ ಈ ದಿನ ನಾವು ಶ್ರೀ ಗಣಪತಿ ದೇವರ ಒಂದು ಅತ್ಯಂತ ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಗಣೇಶ ದೇವರೇ ಹೇಳಿದ ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ 3 ಹೊತ್ತು ಆದಷ್ಟು ಹೆಚ್ಚು ಬಾರಿ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಸಂವತ್ಸರವಿಡೀ ಸುಖ, ಶಾಂತಿ ಹಾಗೂ ಸಮೃದ್ಧಿ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ಕೆಲಸ ಕಾರ್ಯಗಳಲ್ಲಿ ಗೆಲುವು ದೊರೆಯುತ್ತದೆ. ಹೊಸ ಕೆಲಸಗಳನ್ನು ಇವತ್ತು ಶುರು ಮಾಡಿದರೆ ಅದು ನಿರ್ವಿಘ್ನವಾಗಿ ಪೂರ್ಣಗೊಳ್ಳುತ್ತದೆ. ಅಧಿಕ ಪುಣ್ಯ ಫಲ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ದೋಷಗಳು ನಿವಾರಣೆಯಾಗುತ್ತವೆ. ಅನ್ನದ ಕೊರತೆ ಉಂಟಾಗುವುದಿಲ್ಲ ಮತ್ತು ಮುಕ್ತಿಯು ದೊರೆಯುತ್ತದೆ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ಕೀಲು ನೋವು ಇರುವವರು ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ. 1 ಚಮಚ ಶುಂಠಿ ಚೂರ್ಣ ಮತ್ತು 1 ಚಮಚ ಕೊತ್ತಂಬರಿ ಪುಡಿಯನ್ನು 2 ಲೋಟ ನೀರಿಗೆ ಹಾಕಿ ಚೆನ್ನಾಗಿ ಬಿಸಿ ಮಾಡಿ ಕಷಾಯವನ್ನು ತಯಾರಿಸಿಕೊಳ್ಳಿ. ನಂತರ ಈ ಕಷಾಯಕ್ಕೆ 2 ಚಮಚ ಬೆಲ್ಲ ಹಾಗೂ ಅರ್ಧ ಲೋಟ ಹಾಲನ್ನು ಹಾಕಿ ದಿನಕ್ಕೆ 3 ಬಾರಿ ಸೇವಿಸಿ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಓಂ ಗಣಪತಯೇ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ. ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ಭವಿಷ್ಯತಿ ಚ ಸೌಖ್ಯಸ್ಯ ಪಠತೆ ಶೃಣ್ವತೆ ಪ್ರದಂ ಭುಕ್ತಿ ಮುಕ್ತಿ ಪ್ರದಂ ಚೈವ ಪುತ್ರ ಪೌತ್ರಾದಿಕಂ ತಥಾ. ಭವಿಷ್ಯತಿ ಚ ಸೌಖ್ಯಸ್ಯ ಪಠತೆ ಶೃಣ್ವತೆ ಪ್ರದಂ ಭುಕ್ತಿ ಮುಕ್ತಿ ಪ್ರದಂ ಚೈವ ಪುತ್ರ ಪೌತ್ರಾದಿಕಂ ತಥಾ. ಭವಿಷ್ಯತಿ ಚ ಸೌಖ್ಯಸ್ಯ ಪಠತೆ ಶೃಣ್ವತೆ ಪ್ರದಂ ಭುಕ್ತಿ ಮುಕ್ತಿ ಪ್ರದಂ ಚೈವ ಪುತ್ರ ಪೌತ್ರಾದಿಕಂ ತಥಾ. ಭವಿಷ್ಯತಿ ಚ ಸೌಖ್ಯಸ್ಯ ಪಠತೆ ಶೃಣ್ವತೆ ಪ್ರದಂ ಭುಕ್ತಿ ಮುಕ್ತಿ ಪ್ರದಂ ಚೈವ ಪುತ್ರ ಪೌತ್ರಾದಿಕಂ ತಥಾ. ಭವಿಷ್ಯತಿ ಚ ಸೌಖ್ಯಸ್ಯ ಪಠತೆ ಶೃಣ್ವತೆ ಪ್ರದಂ ಭುಕ್ತಿ ಮುಕ್ತಿ ಪ್ರದಂ ಚೈವ ಪುತ್ರ ಪೌತ್ರಾದಿಕಂ ತಥಾ. ಭವಿಷ್ಯತಿ ಚ ಸೌಖ್ಯಸ್ಯ ಪಠತೆ ಶೃಣ್ವತೆ ಪ್ರದಂ ಭುಕ್ತಿ ಮುಕ್ತಿ ಪ್ರದಂ ಚೈವ ಪುತ್ರ ಪೌತ್ರಾದಿಕಂ ತಥಾ. ಭವಿಷ್ಯತಿ ಚ ಸೌಖ್ಯಸ್ಯ ಪಠತೆ ಶೃಣ್ವತೆ ಪ್ರದಂ ಭುಕ್ತಿ ಮುಕ್ತಿ ಪ್ರದಂ ಚೈವ ಪುತ್ರ ಪೌತ್ರಾದಿಕಂ ತಥಾ. ಭವಿಷ್ಯತಿ ಚ ಸೌಖ್ಯಸ್ಯ ಪಠತೆ ಶೃಣ್ವತೆ ಪ್ರದಂ ಭುಕ್ತಿ ಮುಕ್ತಿ ಪ್ರದಂ ಚೈವ ಪುತ್ರ ಪೌತ್ರಾದಿಕಂ ತಥಾ. ಭವಿಷ್ಯತಿ ಚ ಸೌಖ್ಯಸ್ಯ ಪಠತೆ ಶೃಣ್ವತೆ ಪ್ರದಂ ಭುಕ್ತಿ ಮುಕ್ತಿ ಪ್ರದಂ ಚೈವ ಪುತ್ರ ಪೌತ್ರಾದಿಕಂ ತಥಾ. ಭವಿಷ್ಯತಿ ಚ ಸೌಖ್ಯಸ್ಯ ಪಠತೆ ಶೃಣ್ವತೆ ಪ್ರದಂ ಭುಕ್ತಿ ಮುಕ್ತಿ ಪ್ರದಂ ಚೈವ ಪುತ್ರ ಪೌತ್ರಾದಿಕಂ ತಥಾ. ಭವಿಷ್ಯತಿ ಚ ಸೌಖ್ಯಸ್ಯ ಪಠತೆ ಶೃಣ್ವತೆ ಪ್ರದಂ ಭುಕ್ತಿ ಮುಕ್ತಿ ಪ್ರದಂ ಚೈವ ಪುತ್ರ ಪೌತ್ರಾದಿಕಂ ತಥಾ. ಭವಿಷ್ಯತಿ ಚ ಸೌಖ್ಯಸ್ಯ ಪಠತೆ ಶೃಣ್ವತೆ ಪ್ರದಂ ಭುಕ್ತಿ ಮುಕ್ತಿ ಪ್ರದಂ ಚೈವ ಪುತ್ರ ಪೌತ್ರಾದಿಕಂ ತಥಾ. भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा। भविष्यति च सौख्यस्य पठते शृण्वते प्रदम्। भुक्तिमुक्तिप्रदं चैव पुत्रपौत्रादिकं तथा।